येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। शताच्च ठन्यतावशते इति सूत्रम् उक्तमस्माभिः दृष्टं। तत्र यत्र शतम् इति संख्या तत्र विषयः न भवति। यदा शतेन क्रीतं सत्यं, सत्यम् इत्यत्र संख्या नास्ति, संख्यावाचकशब्दः नास्ति, संख्यार्थः नास्ति। शतेन क्रीतं यत्किञ्चित् वस्तुविशेषः इत्यर्थः, तत्र संख्यार्थः नास्ति। तदेव अशते इति उक्तं। यत्र संख्यार्थः न भवति तादृशशतं, तस्मात् ठन् प्रत्ययः भवति अथवा किं भवति, यत् प्रत्ययः भवति इति उक्तं। तर्हि तत्र अशते इति किम् इति तस्य दलप्रयोजनं प्रतिपादयन् अस्ति। शतं परिमाणम् अस्य इति शतकः संख्यः, शतकः इति तत्र प्रयोगः। तत्र शतं परिमाणम् अस्य इति तत्र तस्य प्रयोगः। शतं परिमाणम् अस्य इत्यत्र संख्या विवक्षिता अस्ति। तत्र संख्या विवक्षा अस्ति। तत्र किमस्ति, शतं परिमाणम् अस्य इति अस्ति। तत्र शतस्य संख्यावाचकत्वम् अस्ति। तत्र तस्मिन् उदाहरणे संख्यावाचकत्वम् अस्ति, संख्या विवक्षिता अस्ति। तत्र शतकः किमस्ति, संख्यः इति, अर्थात् अस्मिन् संख्ये शतजनाः सन्ति इति शतकः संख्यः इति। तर्हि तत्र शतशब्दस्य संख्यावाचकत्वम् अस्ति, संख्यार्थे एव शतशब्दः प्रयुक्तः। तेन कारणेन तत्र किं न भवति, ठन् प्रत्ययः वा यत् प्रत्ययः न भवति। तत्र अग्रिमसूत्रमस्ति, संख्यायाः अतिशतन्तायाः कन् इति सूत्रमस्ति। संख्यायाः अतिशतन्तायाः कन् इति सूत्रेण तत्र कन् प्रत्ययः भवति। कन् प्रत्ययः भूत्वा शतकः इति रूपं भवति इति तत् प्रत्युदाहरणं तत्र दत्तम्। तत्र इह प्रत्ययार्थः वस्तुतः प्रकृत्यर्थात् न भिद्यते, तेन ठन्यतौ न, अर्थात् अत्र प्रत्ययार्थः प्रकृत्यर्थः शतसंख्या अस्ति, प्रत्ययार्थः कन् प्रत्ययः अस्ति, परिमाणम् इत्यर्थे भवति। तेन कारणेन प्रत्ययार्थः प्रकृत्यर्थात् न भिद्यते, भिन्नार्थः नास्ति। शतेन क्रीतम् इत्यत्र भिन्नता अस्ति। शतमिति संख्यावाचकशब्दः अस्ति, क्रीतमिति तेन विक्रीतम् इत्यर्थे प्रयोगः। तेन कारणेन सत्यम् इत्यत्र संख्या महत्वपूर्णा नास्ति। अत्र तु तथा नास्ति। अत्र प्रत्ययार्थः कन्नपि संख्यावाचकमस्ति, अनन्तरं प्रकृत्यर्थः अपि। तत्र शतसंख्यां दर्शयति, शतं परिमाणम् अस्य इति संख्यां दर्शयति। तेन कारणेन तत्र पूर्वोक्तप्रमाणेन ठन् प्रत्ययः वा यत् प्रत्ययः न भवति, किन्तु कनेव भवति इति उक्तम्। पुनः असमासे इति अत्र अनुवर्तितमस्ति। असमासे इति अनुवर्तनेन किं भवति, असमासस्य अनुवर्तनेन कः लाभः इति तत्र तस्यापि एकं प्रत्युदाहरणं दत्तं। यत्र समासः भवति तत्र अयं विषयः भवति, यत्र समासः न भव असमासे एव समासः भवति, यत्र समासः नास्ति तत्रैव अयं विषयः भवति। यत्र समासः भवति तत्र तु एतौ द्वौ प्रत्ययौ न स्तः इति। तस्य उदाहरणं द्विशतेन क्रीतं द्विशतकं। तत्र पश्यतु, द्विशतेन क्रीतम् इति अत्र समासविषयः अस्ति। द्वौ च शतं च द्वौ शतम् इति तत्र समासः अस्ति। समासः यत्र भवति तत्र किं नास्ति, तत्रापि एवमेव ठन् प्रत्ययः वा यत् प्रत्ययः वा न भवति। तत्र द्विशतेन क्रीतम् इत्यत्र समासविषयः अस्ति। समासविषयः अस्ति इति कृत्वा तत्रापि यत् वा ठन् न भवति, तत्रापि कन् प्रत्ययः भवति। कन् प्रत्ययः भूत्वा तत्र
द्विशतकम् इति रूपं भवति इति प्रत्युदाहरणद्वयं तत्र एतस्मिन् विषये दर्शितम्। संख्यायाः अतिशतन्तायाः कन् इति अग्रिमं सूत्रम्। ये भवन्तः परिभाष्यन्तुशेखरं पठितवन्तः तत्र एकत्र संख्यायाः अतिशतन्तायाः कन् इति तत्र ज्ञापकरूपेण दर्शितमस्ति। अहं पश्यामि उभयगतिरिह भवति इति सूत्रे स्यात् इति परिभाषायां स्यात्। ये परिभाषा पठितवन्तः स्मरेयुः। संख्यायाः अतिशतन्तायाः कन् इति अग्रिमं सूत्रम्। तत्र किमस्ति इति पश्यामः। संख्यायाः कन् स्यात् आर्हीये अर्थे न तु त्यन्तशतन्तायाः। संख्यायां ति अन्ते यस्य भवति यदा 20 इत्यादि। शतन्तायाः इत्युक्ते शत् अन्ते भवति यत् तद् इत्युक्ते 40 50 30 इत्यादि। तर्हि ति यस्य अन्ते भवति अनन्तरं पुनः शत् यस्य अन्ते भवति तान् संख्यावाचकान् शब्दान् त्यक्त्वा तिश्च शच्च तिशतौ इति अस्ति। तिश्च शच्च तिशतौ तिशतौ अन्तौ यस्याः सा तिशतन्ता इति अस्ति। तिशतन्ता सा तिशतन्ता न तिशतन्ता अतिशतन्ता इति अस्ति सूत्रम्। न तिशतन्ता अतिशतन्ता इति अर्थात् तस्य आशयः नाम ति अन्ते भवति शत् अन्ते भवति तादृशं संख्यावाचकशब्दं त्यक्त्वा इत्यर्थः। अन्यसंख्यावाची प्रातिपदिकेभ्यः किं भवति? आर्हीयेषु अर्थेषु कन् स्यात्, कन् प्रत्ययः स्यात् इति। कन् प्रत्ययः प्रथमवारम् आगतमिति मन्ये। तत्र सूत्रार्थः तु दत्तः अस्ति। अत्र सूत्रे एव सूत्रार्थः दत्तः अस्ति। तत्र संख्यायाः कन् स्यात् आर्हीये अर्थे न तु तदन्ताः। तत्र स्पष्टं सूत्रार्थः स्पष्टः। अनुवृत्ति आर्हाद् इति अनुवर्तते, तद्धिताः इत्यादि यथा पूर्वम् अधिकारः। तर्हि अत्र उदाहरणं पञ्चभिः क्रीतः इति उदाहरणं दत्तमस्ति। पञ्चभिः क्रीतः इत्यर्थे पञ्चकः इति। पञ्चभिः क्रीतः इत्युक्ते पुरातनकालस्य पञ्चमुद्रां दत्त्वा यत्किमपि क्रीतं तत् किमस्ति? पञ्चकः। तर्हि पञ्चशब्दात् पञ्चन् इति शब्दः, पञ्चन् शब्दात् कन् प्रत्ययः, नकारलोपः, विभक्तिकार्ये पञ्चक इति रूपं भवति। बहुकः इति अग्रिमं रूपं। बहुकः, बहु अपि संख्यावाचकमस्ति। बहु इति संख्यार्थेपि प्रयुज्यते। बहुभिः क्रीतः, तत्र किमस्ति? बहुभिः संख्यार्थे नास्ति। बहु तत्र किमस्ति विशेषं नाम तत्रैव उभयगतिरिह भवति इति वदति। पश्यतु, शास्त्रेषु एतादृशशब्दाः यदा संख्या इत्यादि शब्दाः पारिभाषिकरूपेणैव प्रयुज्यते वा अथवा व्यावहारिकलौकिकशब्दानामपि प्रयोगः सूत्रे अस्ति वा इति प्रश्नः। यदा उदाहरणाय एष एव विषयः। संख्या इति लौकिकव्यवहारेपि संख्या अस्ति, संख्या इति एका संज्ञा अपि अस्ति, पारिभाषिकी संज्ञा अपि अस्ति, बहुगणवतुगति संख्या इति। तर्हि अस्मिन् सूत्रे कस्याः विवक्षा अस्ति? पारिभाषिकसंख्या विवक्षा अस्ति वा अथवा लौकिक व्यावहारिकी संख्या विवक्षिता अस्ति वा इति प्रश्नः एषः। अर्थात् व्यावहारिकी विवक्षा अस्ति वा पारिभाषिकी विवक्षा अस्ति वा इति। तर्हि आचार्यः परिभाषयन्तुशेखरे स्पष्टम् उक्तवान् उभयगतिरिह भवति इति। इह इत्युक्ते अस्मिन् शास्त्रे व्याकरणशास्त्रे उभयगतिः भवति इति।
उभयगति इत्युक्ते व्यावहारिक शब्दानामपि तत्र प्रयोगः भवति सूत्रेषु, अनन्तरं पारिभाषिक शब्दानामपि प्रयोगः सूत्रेषु भवति इति। तेन कारणेन अत्र उभयदापि भवति, उभयदापि भवति। इदानीं संख्या इत्युक्ते अस्मिन् सूत्रे लौकिकी संख्या अपि भवति, पारिभाषिकी संख्या अपि भवति। एतत् तेन कारणेन बहु इति शब्दः संख्यासंज्ञकः। बहुगणवतुडति संख्या इति संख्यासंज्ञकः अस्ति बहु इति शब्दः। तेन संख्यासंज्ञा अस्ति इति कृत्वा बहुशब्दादपि कन् प्रत्ययः भवति, बहुक इति रूपं भवति। तर्हि पूर्वोक्तं व्यावहारिकी संख्या, लौकिकी संख्या, बहु इति पारिभाषिकी संख्या, बहु इति पारिभाषिकी संख्या। तस्य अनेन सूत्रेण संख्या संज्ञा भवति, बहुगण वतुडति संख्या इति संख्या संज्ञा भवति। तेन कारणेन तत्र प्रमाणं नाम उभयगतिरिह भवति इति प्रमाणं। तत्र त्यन्तायास्तु साप्ततिकः इति उदाहरणं, यत्र प्रत्युदाहरणं दर्शयति, प्रत्युदाहरणे तु कथं भवति, तत्र साप्ततिकः इति सप्तत्या क्रीतः, 70 रूप्यकाणि दत्वा यत्किमपि क्रीतं तदा सप्तत्या क्रीतः 70 शब्दः, 70 शब्दः रूपे भेदः न भवति। पश्यतु, ठञ् प्रत्ययः भवति, तत्र कन् प्रत्ययः न भवति, ठञ् प्रत्ययः भवति। ठञ् प्रत्ययः भवति यदि क आदेशः भवति, परन्तु तत्र एकवैशिष्ट्यं नाम भेदः भवति, कारणम् अत्र आदिवृद्धिः भवति, पूर्वतन उक्तेषु आदिवृद्धिः न भवति इति। तत्र कन् अस्ति, अत्र ञ अस्ति। तर्हि साप्ततिकः इति रूपं भवति। साप्ततिक इक आदेशः भवति, ठञ् इत्यस्य इक, सप्तति इक, यस्य इति चेत् इकारलोपः, सप्तत् इक आदिवृद्धि साप्ततिक प्रत्युदाहरणमस्ति एतत्। शतन्तायाः इत्यस्य प्रत्युदाहरणमस्ति, तस्य प्रत्युदाहरणमस्ति चात्वारिंशत्कः, चात्वारिंशत्कः इति। चत्वारिंशत् इति चत्वारिंशता क्रीतः, चत्वारिंशता क्रीतः इति। चत्वारिंशता क्रीतः इत्यर्थे 40 शब्दात् ठञ् प्रत्ययः इक, 40 इति शब्दः तेन क्रीतमिति ठञ् प्रत्ययः, 40 इसुसुत्कान्तात् कः इति सूत्रेण तत्र कप् प्रत्ययः क भवति, क आदेशः भवति ठ इत्यस्य स्थाने। तर्हि किं भवति, आदिवृद्धिः भवति। तर्हि 40 क, 40 क। संख्या विषयः अग्रे अनुवर्तते। वतोरिट्वा, वतोः इट्वा इति। यदा वत्, वतु इति अस्ति खलु, वतु, वत्वन्तात्, वतु प्रत्ययान्त संख्या संज्ञा अस्ति तस्य। कन् इति अनुवर्तते, अर्हात् इति अनुवर्तते, तद्धिताः इत्यादि यथा पूर्वं भवति। वतोः इत्यनेन किं गृह्यते, वतु प्रत्ययान्तस्य ग्रहणं करणीयं। प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषां स्वीकृत्य परिभाषाश्रयेण वतुग्रहणेन वतु प्रत्ययान्तस्य ग्रहणं करणीयम्। वतोरित्यनेन प्रत्ययग्रहण परिभाषया तदन्तं गृह्यते। कन् इति प्रथमान्तम् अनुवृत्तम्, वतोः इति पञ्चमी। तत्र किं भवति, वत्वन्तात् इति। वत्वन्तात् कन् कनः इट् वा स्यात् इति। वत्वन्तात् कनः वतु प्रत्ययान्त शब्दः। तत्र वतु प्रत्ययस्य, वतु प्रत्ययान्त शब्दस्य किं भवति, वतु प्रत्ययान्तात्
कनः यत्र कन् प्रत्ययः भवति तस्य कन् प्रत्ययस्य इट् आगमः विकल्पेन स्यात् इति। विकल्पेन स्यात् इट् आगम विधायकं सूत्रमेतत्। इडागम विधायकं सूत्रम्। इडागमः विकल्पेन भवति इत्यर्थः। इडागम विधायकं सूत्रम्। कस्य इडागमः भवति? कन् प्रत्ययस्य इडागमः भवति। कस्मात् परस्य कन् प्रत्ययस्य इडागमः भवति? वतु प्रत्ययान्तात् परस्य कनः इडागमः स्यात् इत्यर्थः। वतु प्रत्ययान्तात् परस्य इटः परस्य कनः इटागमः स्यात्। वयं पश्यामः सूत्रार्थः स्पष्टः अस्ति। तेन कारणेन अग्रे गच्छामः। उदाहरणमस्ति वतु प्रत्ययान्त शब्दस्य एकम् उदाहरणं भवति। तत्र तावत् इति शब्दः। तावत् इति शब्दः। तावत् तद् इति शब्दात् वतुप् प्रत्ययः आगत्य यत्तदेभ्यः परिमाणे वतुप् इति सूत्रमस्ति। यत्तदेभ्यः परिमाणे वतुप् इति सूत्रमस्ति। तेन सूत्रेण वतुप् प्रत्ययः भूत्वा तद् वत् इति स्थिते आसर्वनाम्नः इति सूत्रेण तद् इत्यस्य ता इति भवति। एवं तावत् इति रूपं भवति। हलन्तप्रकरणे आगतमेतत् सर्वमिति मन्ये। तस्य बहुगुणवतुडति संख्या इति सूत्रेण संख्या संज्ञा अस्ति। तावत् इति शब्दस्य वतु अस्ति खलु, वतु प्रत्ययान्त बहुगण वतु वतुडति संख्या इति वतु वतु प्रत्ययान्त शब्दानां संख्या संज्ञा अस्ति। संख्या संज्ञा अस्ति इति कृत्वा तत्र किं भवति? तावत् शब्दात् संख्यायाः अतिशतन्तायाः कन् इति सूत्रेण कन् प्रत्ययः भवति। तर्हि तावत् कन्। इदानीं पश्यतु, वतु प्रत्ययान्तः अस्ति, तस्मात् परः कन् प्रत्ययः। तर्हि तस्य कन् प्रत्ययस्य इडागमः भवति। इडागमः भवति चेत् आद्यन्तौ टगितौ। तर्हि तावत् इ क। तावत् इ क। तावत् ईक इति भवति। तावतिक इति रूपं भवति। तावतिक इति रूपं भवति। पूर्णप्रक्रिया अत्र बालमनोरमायां दत्तमस्ति। तावता क्रीत तावतिकः इत्यर्थे तत्र यत्ततेभ्यः इति वतुप् बहुगुणवतुडति संख्यायाम् इति तत्र संख्यासंज्ञा। संख्यायाः अतिशतन्तायाः कन् इति कन् प्रत्ययः। तत्सर्वं भवति। तत्र किमुक्तं पुनः? वतोरिट्वा इति तावतिकः इति रूपम् अभवत्। अस्तु, तर्हि पुनः अग्रिमं सूत्रमस्ति। अग्रिमं तावतिकः इट् वा स्यात् इति उक्तं। तत् स्पष्टम्। इट् वा स्यात्, इट् वैकल्पिक इट् अस्ति। अन्यथा तु तावत् प्लस् का तावत् का इति, तत्र किमपि नास्ति। अन्यथा यदि इडागमः नास्ति चेत् तावत् कन्, कन्नकारस्य लोपः, तावत् क तावत् क इति रूपं भवति। विंशति त्रिंशद्भ्यां ड्वन्न संज्ञायाम् इति अग्रिमं सूत्रम्। विंशति त्रिंशद्भ्यां ड्वन्न संज्ञायाम् इति पदच्छेदः। विंशति त्रिंशद्भ्यां ड्वन् नवीनः प्रत्ययः। ड्वन् इति प्रत्ययः। ड्वन् इति प्रत्ययः पूर्वं न आगतः। तत्र डकारः इत् भवति, नकारः इत् भवति। तत्र भू इति भवति खलु। डुन् भू भवति। भू इत्यस्य युवोरनाकौ इति सूत्रेण अक आदेशः भवति इति तदेकवारं स्मरतु। डुन् प्रत्ययः भवति चेदपि प्रत्यक्षरूपेण अक भवति। अक भवति। किमर्थं? युवोरनाकौ इति अक आदेशः भवति। अस्तु, विंशति त्रिंशद्भ्यां ड्वन्न संज्ञायाम् इति। तत्र किञ्चित् कार्यदृष्ट्या अत्र किं किं भवति इति पश्यामः। अत्र आचार्यः
एतस्य सूत्रस्य योगविभागः आचार्येण क्रियते किञ्चित् विशिष्टलाभाय सूत्रद्वयम् इति चिन्तनीयम् एतत् योगविभागः कर्तव्यः इति उक्तम् योगविभागः क्रियते चेत् कथं भवति तत्र सूत्रद्वयं करणीयं 20-30भ्याम् इति एकं सूत्रं ड्वन् असंज्ञायाम् इति अपरं सूत्रम् इति योगविभागः करणीयः आभ्यां कन् स्यात् इति भवति उभयोरपि सूत्रयोः उभयोरपि आभ्याम् इति तत्र प्रथममस्ति किं 20-30भ्याम् इति तत्र प्रथमभागे संख्यायाः अतिशतन्तायाः कन् इति सूत्रात् कन् इति अनुवर्तते कन् इत्यस्य अनुवृत्ति क्रियते 20-30भ्याम् इत्येकं सूत्रं ड्वन् असंज्ञायाम् इति अपरं सूत्रम् आद्यं व्याचष्टे मनोरमायां सर्वं दत्तमस्ति कारण अन्यथा डुन् एव भवति तत्र कन् न भवति इति तत्र 20-30भ्याम् इत्येकं सूत्रं ड्वन् इति अपरं सूत्रम् आद्यं व्याचष्टे आभ्यां कन् स्यात् इत्युक्ते 20-30भ्यां किं भवति कन् प्रत्ययः स्यात् इति प्रथमसूत्रस्य अर्थः 20-30 शब्दाभ्याम् आर्हीये अर्थे कन् प्रत्ययः स्यात् इति एकः अर्थः एकं सूत्रम् पुनः अपरं तु किमस्ति द्वितीयं सूत्रं व्याचष्टे तस्य किमस्ति असंज्ञायां ड्वन् अर्थात् संज्ञा भिन्ने यत्र संज्ञा न भवति चेत् तत्र एताभ्यां शब्दाभ्यां कन् इत्यस्य अपवादरूपेण ड्वन् प्रत्ययः भवति इति द्वितीयं सूत्रम् किमस्ति असंज्ञायां तत्र किं किम् अनुवर्तते 20-30भ्याम् इति अनुवर्तते तत्र तेन किं भवति यत्र संज्ञा नास्ति असंज्ञायां किं भवति 20-30भ्याम् 20 अनन्तरं 30 इति शब्देभ्यः कः प्रत्ययः भवति ड्वन् प्रत्ययः भवति इति द्वितीयस्य सूत्रस्य अर्थः एवम् एतस्य योगविभागं कृत्वा सूत्रद्वयं करणीयं प्रथमं तु 20 अनन्तरं 30 इत्यशब्देभ्यः आर्हीयेषु अर्थेषु कन् स्यात् इति एकस्य सूत्रस्य अर्थः द्वितीयं सूत्रम् असंज्ञायां 20-30 इति शब्देभ्यः ड्वन् प्रत्ययः स्यात् इति द्वितीयं सूत्रम् एवं तत्र अर्थद्वयं करणीयम् इति तत्र आचार्यस्य मतं तदेव उक्तं तत्र पश्यतु तत्र अत्यन्त सरलरूपेण अथवा अत्यन्त सूक्ष्मरूपेण अर्थः उक्तः योगविभागः कर्तव्यः आभ्यां कन् स्यात् इत्युक्ते 20-30भ्यां कन् स्यात् असंज्ञायां 20-30भ्यां ड्वन् स्यात् इति तत्र कनः अपवादः भवति द्वितीयं तु कनः अपवादः भवति प्रथमं कन् भवति द्वितीयेन सूत्रेण किं भवति अपवादरूपेण ड्वन् प्रत्ययः विधीयते तर्हि 20 इति शब्दात् यत्र 20 इति प्रथमम् उदाहरणं पश्यामः विंशकः इति उदाहरणं 20 इति शब्दः 20 का प्रत्ययः भवति चेत् भवन्तः जानन्ति असंज्ञायाः प्रथमं डुन् 20 डुन् 20 अक वु इत्यस्य अक आदेशः 20 अक 20 अक इति स्थिते ति 20 इति एकं सूत्रमस्ति तेन सूत्रेण 20 इत्यस्य ति इत्यस्य लोपः भवति ति 20 इति सूत्रं ति 20 इति सूत्रेण ति 20 इति सूत्रेण ति इत्यस्य लोपः भवति 20 अक 20 अक इति स्थिते तत्र पररूप एकादेशः भवति पररूपे एकादेशे विंशक इति रूपं भवति
विंशत्याक्रीत इत्यर्थः टिलोपः अरे त्रिंशक इति उदाहरणमस्ति त्रिंशक अग्रिमं किमस्ति त्रिंशक त्रिंशक इत्यत्र किं भवति त्रिंशक तत्र कः शब्दः भवति त्रिंशत् इति शब्दः त्रिंशत् इति शब्दः भवति त्रिंशत् इति शब्दात् ड्वन् प्रत्ययः तत्र टिलोपः भवति डित् अस्ति खलु ड्वन् टित् अस्ति पूर्वं तु विंशतेः कृते भिन्नं सूत्रमेव कृतमासीत् भिन्नः टिलोपः नासीत् अत्र टिलोपः भवति त्रिंश अक त्रिंशक इति रूपं भवति संज्ञायां तु किं भवति कन् प्रत्ययः भवति एतदुक्तम् असंज्ञायां संज्ञायां तु विंशतिकः त्रिंशत्कः इति कन् प्रत्ययान्तः शब्दः विंशति प्लस् का विंशतिका त्रिंशत् प्लस् का त्रिंशत्का इति रूपद्वयं भवति एवं तत्र संज्ञायाम् असंज्ञायां विंशकः त्रिंशकः इति रूपं यदा नाम भिन्ने संज्ञा नाम्नि संज्ञार्थे तत्र किं भवति तत्र विंशतिका त्रिंशत् इति त्रिंशत् त्रिंशकः इति एवम् अस्ति कंसात् अग्रिमं सूत्रं कंसात् टिठन् इति प्रत्ययः अस्ति टिठन् इति प्रत्ययः नवीनः प्रत्ययः इति मन्ये टिठन् टि इति एतदर्थमस्ति तत्र ङीपु प्रत्ययनिमित्तमस्ति टिट्ठाणञ् इति निमित्तं तत्र टि अस्ति ठन् इति प्रत्ययः टि तदर्थं दत्तं तत्र टि टिट्ठाणञ् इति तत्र ङीपु प्रत्ययसिद्धिनिमित्तं तत्र तत्कृतमस्ति तत्र पुनः आर्हादिति अनुवर्तते तद्धिताः इत्यादिकं यथा पूर्वं भवति ट टित् इकारः उच्चारणार्थः तत्र किं भवति तदेव उक्तं टि लोप ङीपर्थः इकारः उच्चारणार्थः कंसिकः कंसिकी इति रूपं भवति द्वयं भवति कंसिकः कंसिकी इति रूपद्वयम् परिमाणवाचकः शब्दः अस्ति कंसः परिमाणवाचकः शब्दः अस्ति यदा एक कंसः इत्युक्ते पञ्च वा षड् सेर् इति उच्यते तदेव एकः कंसः परिमाणवाचकः शब्दः तत्र कंसः इति परिमाणवाचकः शब्दः परिमाणवाचकः शब्दः सः तस्मात् तद् भवन्तः अनन्तरं पश्यन्तु परिमाणवाचकशब्दान् तत्र के सन्ति इति ह्यः स्वादी किमपि प्रेषितवती आसीत् भवती गणे अपि योजयितुं शक्नोति एकं परिमाणवाचकानाम् अस्तु तत्र कंसशब्दः कंसेन क्रीतम् इत्यर्थे कंसशब्दात् किं भवति कंसशब्दात् टिठन् इति प्रत्ययः भवति कंस टिठन् कंस ठ तस्य स्थाने इक आदेशः कंस इक यस्यति च इति अकारलोपः कंस इक कंसिका इति रूपं भवति पुल्लिङ्गे विभक्तिकार्ये कंसिकः इति रूपं पुल्लिङ्गे स्त्रीलिङ्गे तु कंसिकी इति रूपमस्ति तत्र ङीपु प्रत्ययः भवति प्रथम एकवचने कंसिकी इति रूपं भवति अर्धशब्दादपि ठिठन् प्रत्ययः भवति इति वार्तिकं
अर्धात् च इति वक्तव्यम्, अर्धात् चेति वक्तव्यम् इति वार्तिकम्, अर्धात् चेति वक्तव्यम् इति वार्तिकम्। तत्र विशिष्य किमपि वक्तव्यं नास्ति, तत्र मनोरमायां दृष्टवान्, तत्र किमपि नास्ति। अर्धात् चेति वक्तव्यम् इति वार्तिकम्। तत्र अर्धात् अपि किं तर्हि अर्धशब्दः, अर्धशब्दात् किं भवति, आर्थिकः इति रूपं भवति। अर्धं कार्षापणम् इत्यर्थे अर्धशब्दस्य प्रयोगः। कार्षापणम् इति भवन्तः जानन्ति, तद्वयं पूर्वमपि दृष्टवन्तः, कश्चन नाणयविशेषः कार्षापणम्। तर्हि अर्धेन क्रीतः अथवा अर्धेन क्रीता वा इति विग्रहे अर्धेन क्रीतः अथवा अर्धेन क्रीता वा इति विग्रहे अर्धशब्दात् टिठन् प्रत्ययः भूत्वा यदा पूर्वोक्तप्रकारेण कंसिकः कंसिकी इव, अर्धिकः अर्धियी इति रूपद्वयं भवति। अर्धिकः इति पुल्लिङ्गे, अर्धियी इति स्त्रीलिङ्गे। इतोपि एकं वार्तिकमस्ति। कार्षापणात् टिठन् वक्तव्यः, प्रतिः आदेशश्च वा। कार्षापणशब्दः, कार्षापणमपि एवमेव परिमाणविशेषः। कार्षापणशब्दात् टिठन् वक्तव्यः। तत्र कार्षापणशब्दस्य स्थाने विकल्पेन प्रति इति आदेशः अपि स्यात्। विषयद्वयम्। कार्षापणशब्दात् टिठन् प्रत्ययः अपि भवति, विकल्पेन कार्षापणशब्दस्य प्रति आदेशः अपि भवति। प्रति आदेशः भवति। किमपि नास्ति, तत्र किं भवति, टिठन् प्रत्ययः भवति चेत् कार्षापणिकः इति पुल्लिङ्गे, कार्षापणशब्दात् ठ इक यथा पूर्वं कार्षापणिकः, स्त्रीलिङ्गे तु टिट्ठाणञ् इति कार्षापणिकी इति भवति। कार्षापणशब्दस्य स्थाने यदि प्रति इति आदेशः भवति तर्हि रूपं कथं भवति? कार्षापणशब्दस्य स्थाने प्रति इति भवति, तर्हि प्रतीकः प्रतीकी इति रूपद्वयं भवति। प्रतीकः प्रतीकी इति रूपद्वयं भवति। विशेषतया वक्तव्यं किमपि नास्ति। कार्षापणशब्दस्य स्थाने प्रति इति आदेशः, प्रतिठन् प्रति इक इकारलोपः प्रत इक प्रतीक। शूर्पादन्यतरस्याम् इति अग्रिमं सूत्रम्। शूर्पादन्यतरस्याम् इति अग्रिमं सूत्रम्। शूर्पेण क्रीतं शौर्पम्। शूर्पाद् अन्यतरस्याम् अर्हात् तद्धिताः ज्ञाप्रातिपदिकात् इति सर्वं भवति। अर्हीयेषु अर्थेषु शूर्पशब्दात् अन्यप्रत्ययः स्यात् विकल्पेन, अन्यतरस्याम् इति उक्तम्। अन्यतरस्यां नाम विकल्पेन। शूर्पशब्दस्य परिमाणवाची ठञ्प्रत्यये प्राप्ते तत् अपवादरूपेण अन्य पक्षे विधीयते, वैकल्पेन विधीयते। वस्तुतः किमस्ति, अत्र एवमस्ति, शूर्पशब्दस्य परिमाणवाची, शूर्पशब्दः परिमाणवाची अस्ति। एवम् एकशूर्पपरिमितम् इति परिमाणवाची अस्ति। तेन शूर्पशब्दस्य परिमाणवाचित्वात् ठञि प्राप्ते तत् अपवादरूपेण अन्य पक्षे विधीयते, पक्षे ठञ्। परिमाणवाचित्वात् इति अस्ति। तर्हि शूर्पशब्दात् यदा किं भवति, के प्रत्ययः भवन्ति, अन्य प्रत्ययः भवति चेत् शौर्पम् इति रूपं, ठञ् प्रत्ययः भवति चेत् शौर्पिकम् इति रूपम्। शौर्पिकम् इति रूपं भवति।
शूर्प शब्द शूर्प अन्य शूर्प आ आदिवृद्धि शौर्प आ यस्येति चेति आकार लोपः शौर्पम ठन् प्रत्ययः भवति शौर्पिकम् नपुंसकलिङ्गम् शतमान विंशतिक सहस्र वसनाद् अण् इति अग्रिमं सूत्रम् शतमान विंशतिक सहस्र वसनाद् अण् शतमान विंशतिक सहस्र वसन एतेभ्यः शब्देभ्यः अर्हादिषु अर्थेषु कः प्रत्ययः भवति अण् प्रत्ययः